नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहंकारा वियन्ति विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेत् दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहंकारा वियन्ति विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेत् दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहंकारा वियन्ति विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेत् दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहंकारा वियन्ति विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेत् दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहंकारा वियन्ति विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेत् दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहंकारा वियन्ति विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेत् दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहंकारा वियन्ति विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेत् दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहंकारा वियन्ति विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेत् दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहंकारा वियन्ति विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेत् दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहंकारा वियन्ति विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेत् दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहंकारा वियन्ति
विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेद्दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहङ्कारा वियन्तिः विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेद्दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहङ्कारा वियन्तिः विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेद्दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहङ्कारा वियन्तिः विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेद्दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहङ्कारा वियन्तिः विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेद्दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहङ्कारा वियन्तिः विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेद्दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहङ्कारा वियन्तिः विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेद्दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहङ्कारा वियन्तिः विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेद्दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहङ्कारा वियन्तिः विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेद्दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहङ्कारा वियन्तिः विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेद्दण्डवद्भूमा आश्वचाण्डालगोखरम् नरेष्वभीक्ष्णं मद्भावं पुंसो भावयतोचिरात् स्पर्धासूया तिरस्कारा साहङ्कारा वियन्तिः विसृज्य स्मयमानान् स्वान् दृशं व्रीडां च दैहिकीं प्रणमेद्दण्डवद्भूमा आश्वचाण्डालगोखरम्